କେତେ ବଢ଼ିଆ ଝୋଟି ମୋତେ ଏମିତି ଟିକେ ବୁଝେଇଥାନ୍ତା ହେଲେ। କାଠ ଅଛି କି କିଛି କହିଲ? କାଠ ଅଛି ବୋଲେ ଯିବା ବାହାରକୁ ଲଗେଇଦେବା। କାଠ, କାଠ କ'ଣ କର? କାଠ ଅଛି ଯେ କାଠରେ ରୋଷେଇ କରିବ କି? ଆଉ ଇଆଡ଼େ ଟିକେ ଖବର କେମିତି ଜଳୁଛି? ଏଟା ଇଏ କରିକିନା ବସେଇ ଦେଇଥାନ୍ତେ ନା, କାଠ ଲଗେଇକିନା। ଏମିତି ଜଳୁଛି ଯେ କେତେ? ଟିକେ କଚ କଚ କରି ପାଣି ଦେଇଦେছে ନା ଉଠୁଥିଲେ। କ'ଣ ଖାଉଛୁ? ଦେଖେଇଦେ, ଫ୍ଲେଭର ଦେଖିଦେ ଟିକେ। କ'ଣ ହେଇଛି? କେମିତି ଏଇଟା ରେଡ଼ି କେତେବେଳେ ହବ? ମାଧବ ମାଧବ ହରି ସ୍ମରନ୍ତି ସାଧବ ନିତ୍ୟಂ ସର୍ବକାରେ। श्रेष्ठते लक्ष्मी च पत्न्या भरात्रे पार्थनक्षत्राणि रूपमसङ्गं व्यासमिसन्नि। ଚନ୍ଦନ ସମସ୍ତେ ଲଗେଇଲା, ତାଙ୍କୁ ଲଗେଇଲେ କି ଗୋଟେ ମାଗି ହବ। पापकानः सरस्वती बाधिरे बाधिनीवती यज्ञवस्तु धिया वसुः। कावेरी सरस्वती नर्मदे सिंधु कावेरी जलसंगम सन्निधे करो कुरुक्षेत्रे गया गंगा प्रभास पुष्कराणि च एतानि पुण्यतीर्थानि सामान्य अर्घ संस्कार कर्मणे विनियोगः। हम दशकुलात्मने धर्माय नमः, ज्ञानाय नमः, वैराग्याय नमः, अनुसृजाय नमः, मध्यब्रह्मणे नमः, धात्रे नमः, विधात्रे नमः, गंगाय नमः, जमुनाय नमः, गोदावर्य नमः। हम जलबिंबाय विद्महे मेनरूपाय विद्महे तन्नो जल प्रचोदयात्। जलबिंबाय विद्महे मेनरूपाय विद्महे तन्नो जल प्रचोदयात्। जलबिंबाय विद्महे मेनरूपाय विद्महे तन्नो जल प्रचोदयात्। आपो इष्टामय भुव स्थानोर्जधातनः मरणाय चक्षसो यवशिवोत्तमरसः तस्य राजातनः उषत्रेव मात्रः तस्मारङ्गमामव यस्य भयजुनथ आपजनो यथातनः अस्य श्रेः। आसनमन्त्रेभ्यः भैरवष्टऋषिः जुदेवचन्द्रः शिखरो देवता अनन्तबीजं पृथिवीशक्त्यन्तरिक्षे किलकं ममासिद्ध्यन्ते विनियोगः। पृथ्वी तो या धोता लोकाधिवित्तं विष्णुना धृत्वा पञ्चधामवित्तं पवित्रमाश्रम करहो वसुधे गर्भ शेषस्य शेषस्य परिशायिनि स्थानमे धैर्मे धरित्रमहे अपसर्वन्दाते भूता जे भूता। ओम नमः श्री विष्णु हर विष्णु हर विष्णु शुक्लांबरं धरं विष्णुं शशिवन्नन्दतरभुजं प्रसन्नवर्धनमध्याये सर्वविघ्नप्रशान्तये स्मृते सकलकल्याणं भासं यत्र जायते पुरुषोत्तमं जनित्रं प्रजा विशरणं हरे शङ्खचक्रगदापाणि द्वारिकानुलियच्युतो गोविन्दः पुण्डरीकाख्य रक्षिमां शरणागतः। ओम नमः श्री विष्णु हर विष्णु हर विष्णु। अद्ययः पुण्यहनि विशिष्टाभोपदेशे भाद्रवमासे कृष्णे पक्षे अद्ययः द्वितीयायां तिथौ अद्ययः भार्गववासरे अद्ययः भार्गववासरे अद्ययः रामाध्यानक्षत्रे सिंहरासस्रे रात्रे कुम्भराशि संभ्रमते यथाकरचरसु भौमादि ग्रह योग लग्न कर्ण मुहूर्त कालसकेषु एवं विधि विशेषण विशिष्टायां पुण्ययां शुभ पुण्यैकः मालकानगिरि ग्राम निवासी ଆପଣ ଗୋତ୍ରଟା ଗୋତ୍ର नागोत्तगोत्रसहस्रमाणः वसन्त सुगुण वसन्त वसन्त गोत्रमयः तस्य भार्ययाः। ॐ गङ्गणपतये। ॐ गङ्गणपतये। ॐ गङ्गणपतये। ध्रुपदिपार्थे संस्कारः। प्रेक्षणं प्रोक्षणं चैव ताडनं च वकुण्ठनं धरमुद्रामूर्तिकृत्य महामुद्राः प्रवीकरणानि। ॐ वक्रतुण्ड महाकाय सूर्यकोटि समप्रभः आचमनं सदा हस्ते पुष्पार्पितं कुरु स्वाहा। हस्ते पुष्पार्पितं कृत्वा प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा, कर्मकाय नमः, कर्म कर्मार्थयाचमनं सदा। ॐ गं गणपतये तव चरणारविन्दयुगले सचन्दन पुष्पाणि भवषडः। ॐ तद्विष्णुं परमं पदं सदा पश्यन्ति सूरयोः देवीव चक्षुरादतौ। नमो नारायणाय विष्णवे नमः। नमो नारायणाय विष्णवे आवाहयामि। नमो नारायणाय विष्णवे अत्र आगच्छतः। नमस्कारः। य गच्छ य तिष्ठ अत्राधिष्ठानं कुरुमत्कुरुतापयागुण्यत आवाहन संतापन सन्निधान निरोधनं सकलीकरण अवकुण्ठनं धनमुद्रामतिकृत्य महामुद्राः प्रवीकरणानि। ॐ नमो नारायणाय विष्णवे गन्धो नमः। ॐ नमो नारायणाय विष्णवे पुष्पाणि वच। ॐ नमो नारायणाय विष्णवे धूप स्वाहा। ॐ नमो नारायणाय विष्णवे दीप स्वाहा। धूपदिपार्थे आचमनं सदा ततः नैवेद्य संस्कारः। वृक्षणं प्रोक्षणं चैव ताडनं चावगण्डनं धनमुद्रामतप्रत्य महामुद्रा परमीकरणानि। ॐ तद्विष्णुं परमं पदं सदा पश्यन्ति सूरयोः दिवि चक्षुरातनं। नमो नारायणाय विष्णवे एषः स्वाहा। नैवेद्यं आचमनं सदा हस्ते पुष्पार्पितं गृहीत्वा ॐ प्राणाय स्वाहा, अपानाय स्वाहा, ज्ञानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा, कर्म कर्मार्थे आचमनीयं सदा। ॐ नमो नारायणाय विष्णवे भुजङ्ग ध्रुवावलाख्यतः पुष्पाणि भौषडो। ॐ त्र्यम्बकं ददामे सुगन्धमुष्टिवर्धनं उर्वारुकुन्दनाथमूर्तिर्मक्ष्यमावितातः। ॐ त्र्यम्बकरुद्राय नमः शिवाय नमः। त्र्यम्बकरुद्राय नमः शिवाय आवाहयामि। त्र्यम्बकरुद्राय नमः शिवाय अत्र आगच्छतः। नमस्कारः। य गच्छ य तिष्ठ अत्राधिष्ठानं कुरुमत्कुरुतापयागुण्यतावाहन संतापन सन्निधान निरोधनं सकलीकरणम् अवकुण्ठनं धनमुद्रामूर्तिकृत्य महामुद्राः प्रमीकरणानि। ॐ त्र्यम्बकरुद्राय नमः शिवाय नमः। ॐ त्र्यम्बकरुद्राय नमः शिवाय। ॐ त्र्यम्बकरुद्राय नमः शिवाय। स्वाहा। ॐ त्र्यम्बकरुद्राय नमः शिवाय। दीप स्वाहा। ओ नैवेद्य संस्कारः। नैवेद्य संस्कारः। प्रेक्षणं प्रेक्षणं प्रोक्षणं चैव ताडनं च अवकुण्ठनं धनमुद्रामूर्तिकृत्य महामुद्राः प्रमीकरणानि। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं प्रवारकमिव बन्धनात् त्र्यम्बकरुद्राय नमः शिवाय सहमृत नैवेद्यं स्वाहा। नैवेद्यां दयाचोन्यं सदा हस्ते पुष्पागतं गृहीत्वा प्राणाय स्वाहा, अवानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा, कर्मकाय नमः, कर्म कर्मार्थयाचोन्यं सदा। ॐ त्र्यम्बकरुद्राय नमः शिवाय तव चरणारविन्दयुगले स्वचन्दन पुष्पाणि भवषडः। ॐ अम्बे अम्बिके अम्बालिके नमानित्य कश्चनः स्वासुकसुभद्रके कम्पिलवासिन अम्बिकाय नमः। अम्बिकाय आवाहयामि। अम्बिकाय अत्र आगच्छतः। नमस्कारः। य गच्छ य तिष्ठ अत्राधिष्ठानं कुरुमत्कुरुतापयागुण्यत आवाहन संतापन सन्निधान निरोधनं सकलीकरण अवकुण्ठनं धनमुद्रामूर्तिकृत्य महामुद्राः प्रमीकरणानि। ॐ अम्बिकाय गन्धो नमः। ॐ अम्बिकाय पुष्पाणि वच। ॐ अम्बिकाय स्वाहा। ॐ अम्बिकाय स्वाहा। ध्रुपदिपार्थे आचमनं। पुण्यं सदा ततः नैवेद्य संस्कारः प्रेक्षणं प्रोक्षणं चैव ताडनं च अवकुण्ठनं धनमुद्रामूर्तिकृत्य महामुद्राः परमेकृणानयम् अहमम्बे अम्बिके अम्बे अम्बिके अम्बालिके नमाने कश्चन स्वास्वास्वाद्रिके कश्चन च हिरण्येन सवितारतेन देवजाति भवनान पश्चनः ॐ सूर्यनारायणाभ्यं नमः। ॐ सूर्यनारायणाय आवाहयामि। सूर्यनारायणाय अत्रागच्छतः नमस्कारः। यगच्छ यतिष्ठ अत्राधिष्ठानं गुरुमत्कृतापजागृह्णतावाहनसन्तापनशनिधानशनिरोधनं अवकुण्ठनं धनमुद्रामूर्तिकृत्य च हिरण्येन सवितारतेन देवजात भवनान पश्चनः सूर्यनारायणाय एषः अमृत नैवेद्यं स्वाहा नैवेद्यान्याचोन्यं सदा अस्ति पुष्पागतं स्वाहा प्राणाय स्वाहा अवानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा।